ॐ नमो भगवते वासुदेवाय। अथ पञ्चमोऽध्यायः। नारद उवाच। देवदेव नमस्तेऽस्तु भूतभावनपूर्वज। तद्विजानीहि यज्ञानम् आत्मतत्त्वनिदर्शनं। यद्रूपं यदधिष्ठानं यदसृष्टमिदं प्रभो। यत्सन्तं यत्परं यच्च तत्तत्त्वं वद तत्त्वतः। सर्वं ह्येतद् भवान् वेद भूतभव्य भवत्प्रभुः। कराम् अलगवत् विश्वं विज्ञानावसितं तव। यद्विज्ञानो यथाधारो यत्परस्त्वं यथात्मकः। एकसृजसि भूतानि भूतैरेवात्ममायया। आत्मन्भावयसेतानि न पराभावयन् स्वयम्। आत्मशक्तिम् अवष्टभ्य ऊर्णनाभिरिवाक्लमः। नाहं वेद परं ह्यस्मिन् नापरं न समं विभो। नामरूपगुणैर्भाव्यं सदसत्किञ्चिदन्यतः। स भवान् अचरद् घोरं यत्तपसु समाहितः। तेन खेदयसेनस्त्वं पराशङ्कां प्रयच्छसि। एतन्मे पृच्छतः सर्वं सर्वज्ञ सकलेश्वर। विजानीहि यथैवेदम् अहं बुद्ध्येऽनुशासितः। ब्रह्मोवाच। सम्यक् कारुणिकस्येदं वत्सते विचिकित्सितं। यदहं चोदितः सौम्य भगवद्वीर्यदर्शने। नानृतं तव तच्चापि यथा मां प्रब्रवीषि भोः। अविज्ञाय परं मत्त एतावत् त्वं यतो हि मे। येन स्वरोचिषा विश्वं रोचितं रोचयाम्यहम्। यथार्घो अग्निर्यथा सोमो यथाऋक्षग्रहतारकाः। तस्मै नमो भगवते वासुदेवाय धीमहि। यन्मायया दुर्जयया मां ब्रुवन्ति जगद्गुरुं। विलज्जमानया यस्य स्थातुमीक्षापते मुया। विमोहिता विकथन्ते ममाहम् इति दुर्धियः। द्रव्यं कर्म च कालश्च स्वभावो जीव एव च। वासुदेवात् परो ब्रह्मन् न चान्यो अर्थोऽस्ति तत्त्वतः। नारायण परा वेदा देवा नारायणाङ्गजाः। नारायण परा लोका नारायण परामगाः। नारायण परो योगो नारायण परं तपः। नारायण परं ज्ञानं नारायण परा गतिः। तस्याभिद्रष्टुरीशस्य कूटस्थस्य अखिलात्मनः। सृज्यं सृजामि सृष्टोऽहम् ईक्षयैवाभिचोदितः। सत्त्वं रजस्तम इति
निर्गुणस्य गुणास्त्रयः स्थितिसर्गनिरोधेषु गृहीता मायया विभोः कार्यकारणकर्तृत्वे द्रव्यज्ञानक्रियाश्रयाः बध्नन्ति नित्यधा मुक्तं मायिनं पुरुषं गुणाः स एष भगवान् लिङ्गैः त्रिभिरेभिरधोक्षजः स्वलक्षितगतिर्ब्रह्मन् सर्वेषां मम चेश्वरः कालं कर्म स्वभावं च मायेशो मायया स्वया आत्मन्यदृच्छया प्राप्तं विभुभूषुरुपादधे कालाद्गुणव्यतिकरः परिणामस्वभावतः कर्मणो जन्ममहतः पुरुषाधिष्ठिताद् अभूत् महतस्तु विकुर्वाणाद् रजसत्वो बभृंहितात् तमप्रधानस्तु अभवत् द्रव्यज्ञानक्रियात्मकः सोऽहङ्कार इति प्रोक्तो विकुर्वन् समभूत्त्रिधा वैकारिकस्तैजसश्च तामसश्चेदि यद्भिथा द्रव्यशक्तिक्रियाशक्तिर्ज्ञानशक्तिरिति प्रभो तामसात् अभिभूताधेर्विकुर्वाणात् अभून् नभः तस्य मात्रा गुणशब्दो लिङ्गं यद्द्रष्टृदृश्ययोः नभसोत विकुर्वाणाद् अभूत्स्पर्श गुणो निलः परान्वयात् शब्दवाञ्च प्राण ओजस्सहो बलं वायोरपि विकुर्वाणाद् कालकर्म स्वभावतः उदपद्यत तेजो वै रूपवत् स्पर्शशब्दवत् तेजसस्तु विकुर्वाणाद् आसीद् अम्बो रसात्मकं रूपवत् स्पर्शवच्चाम्बो घोषवच्च परान्वयात् विशेषस्तु विकुर्वाणाद् अम्बसो गन्धवान् अभूत् परान्वयात् रसस्पर्श शब्दरूपगुणान्वितः वैकारिकान् मनोजज्ञे देवा वैकारिका दश दिक्वातार्कप्रचेतोऽस्वि वह्नीन्द्रोपेन्द्रमित्रगाः तैजसात्तु विकुर्वाणाद् इन्द्रियाणि दशाभवन् ज्ञानशक्तिः क्रियाशक्तिर्बुद्धिप्राणश्च तैजसौ श्रोत्रं त्वग्घ्राणदृग्जिह्वा वाग्दोर्मेढ्राङ्घ्रिपायवः यदैते असङ्गता भावा भूतेन्द्रियमनोगुणाः यद् आयतननिर्माणे न शेकुर्ब्रह्मवित्तम तथा संहत्य चान्योन्यं भगवच्चक्तिचोदिताः सद्दसत्त्वम् उपाधाय
चोभयं सश्रुजुर्ह्यदः वर्षपूगः सहस्रान्ते तदण्डम् उत केशयं कालकर्मस्वभावस्तो जीवो अजीवम् अजीवयत् स एव पुरुषस्तस्माद् अण्डं निर्भित्य निर्गतः सहस्र ऊरु अङ्घ्रिबाहु अक्षः सहस्रानन शीर्षवान् यस्येहावयवैर्लोकान् कल्पयन्ति मनीषिणः कट्यादिभिरतः सप्त सप्तोर्ध्वं जगनादिभिः पुरुषस्य मुखं ब्रह्म क्षत्रमेधस्य बाहवः ऊर्वोर्वैश्यो भगवतः पद्म्यां शूद्रोऽपि अजायत भूर्लोकः कल्पितः पद्भ्यां भुवर्लोकोऽस्य नाभितः हृदा स्वर्लोक उरसा महर्लोको महात्मनः ग्रीवायां जनलोकश्च तपोलोकस्तनद्वयात् मूर्धभिः सत्यलोकस्तु ब्रह्मलोकः सनातनः तत्कट्यां चातलं क्लिप्तम् ऊरुभ्यां वितलं विभोः जानुभ्यां सुतलं शुद्धं जङ्घाभ्यां तु तलातलं महातलं तु गुल्पाभ्यां प्रपदाभ्यां रसातलं पादालं पादतलत इति लोकमयः पुमान् भूर्लोकः कल्पितः पद्भ्यां भुवर्लोकोऽस्य नाभितः स्वर्लोकः कल्पितो मूर्ध्ना इति वा लोककल्पना। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः।